ஓம் ஸ்ரீ குருभ्यो நமः. ஹரி ஓம். அஸ்ய ஸ்ரீ திவ்யமங்களாத்யான மகாமந்திரஸ்ய ஆனந்த தட்சிணாமூர்த்திரிஷயே நமः. பங்கிஸ்சந்தசே நமः. ஸ்ரீ ராஜராஜேஸ்வரி பரதேவதாயை நமः. ஐம் பீஜம் சௌ சக்தி क्लीं कीलकं श्रीराजराजेश्वरी प्रसादसिद्ध्यर्थे जपे विनियोगः. ऐं अंगुष्ठाभ्यां नमः. क्लीं तर्जनीभ्यां नमः. सौः मध्यमाभ्यां नमः. ऐं अनामिकाभ्यां नमः. क्लीं कनिष्ठिकाभ्यां नमः. सौः करतलकरपृष्ठाभ्यां नमः. ऐं हृदयाय नमः. क्लीं शिरसे स्वाहा. सौः शिखायै वषट्. ऐं कवचाय हुं. क्लीं नेत्रत्रयाय वोषट्. सौः अस्त्राय फट्. भूर्भुवस्वरमिति दिग्बन्धः. ध्यानम् आरक्ताभां त्रिनेत्रां मणिमकुटमयीम् अक्षमालां दधानां हस्ताम्बोजैः सपाशाङ्कुशमदनधनुस्सायकैर्विस्फुरन्तीम् आपीनोत्तुङ्गवक्षोरुगपरिविलसत्तारहारोज्ज्वलाङ्गीं ध्यायेत् कामाङ्गसंस्थामरुणिमवसनाम् ईश्वरीमीश्वराणाम्. लं पृथिव्यात्मिकायै गन्धं कल्पयामि. हम आकाशात्मिकायै पुष्पं कल्पयामि. यं वायुवात्मिकायै धूपं कल्पयामि. रं वन्यात्मिकायै दीपं कल्पयामि. वं अमृतात्मिकायै अमृतं कल्पयामि. सं सर्वात्मिकायै समस्तोपचारान् कल्पयामि. श्रीदेव्युवाच. देवदेव महादेव सच्चिदानन्दविग्रह पञ्चकृत्य परेशान परमानन्ददायक श्रीराजराजराजेशी या स्त्री त्रिपुरसुन्दरी तस्याध्यानं ममाचक्ष्व यदि ते करुणामयी. ईश्वर उवाच. लक्षवारसहस्राणि वारितापि पुनः पुनः स्त्रीस्वभावान् महादेवी पुनस्त्वं परिपृच्छसि. इतः पूर्वं मया नोक्तं गोप्याद्गोप्यतरं शिवे येनाहमपि युद्धेषु देवासुरजयी सदा निगमागमकोटीनां सारात् सारतरं शिवे. श्रीराजराजराजेश्यात् ध्यानं सर्वोत्तमोत्तमं तव स्नेहात् प्रवक्ष्यामि भोगमोक्षप्रदं नृणाम्. सर्वरोगारिमृत्युग्रं सर्वसौभाग्यवर्धनं भूतप्रेतपिशाचादि कृत्यादिशमनं शुभं. यद्यानाज्जननी गर्भे न पुनर्जायते नरः अनेककोटिब्रह्माण्ड कोटीनां बहिरूर्ध्वतः सहस्रकोटिविस्तीर्ण सुधासिन्धोस्तु मध्यमे रत्नद्वीपे जगद्वीपे शतकोटिप्रविस्तरे पञ्चविंशतितत्त्वात्म पञ्चविंशतिवप्रकैः नवरत्नमयैः स्तम्भैः हाटकाकलितैः शुभैः अनेककोटिविततैः मणिकुट्टिममण्डितैः जातीचम्पकपुन्नाग केतकी बगुलादिभिः विल्वैश्च सककारैश्च कल्पकैश्च कदम्बकैः मन्दारपारिजातैश्च सन्तानाद्यैः सुशोभितैः सर्वर्त्वकुसुमैः सर्ववाञ्छितार्थफलप्रदैः वसन्तमन्मथानीकरक्षितैः पक्षिसङ्कुलैः नदीनदसहस्रैश्च सुधादिकरसोत्तमैः स्वर्णदीसतसागस्रैः कूलोद्यत्कल्पपादपैः स्वर्णसारसहंसालि लसत्सौवर्णपङ्कजैः अन्यैश्च विविधैः पक्षिलक्षैः पूर्णैः सुलक्षणैः शतयोजनमुन्नम्रैर्गोपुराट्टालमण्डपैः रविकोटिसमप्रख्यैः काञ्चनैर्मणितोरणैः अनेकादित्यसङ्काशैर्विराजितदिगन्तरैः त्रिलक्षयोजनायाम महापद्मवनावृते सहस्रयोजनायाम चिन्तामणिगृहान्तरे नवशक्तिलसद्योगपीठे
समेत त्वमयाम्बुजे शतयोजनविस्तीर्णे श्रीचक्रान्तस्त्रिकोणके चतुष्पीठान्तरे बिन्दौ चन्द्रसूर्याग्निकोटिभे पञ्चब्रह्मात्मके मञ्चे सर्वतत्त्वमये शुभे महामायाय वनिका महते सुबृहत्तरे षषडाशनषट्कोणे चतुरासनगर्भिते तुर्यपीठान्तषट्त्रिंशत्तद्वोद्दध्वंसदूलिके सर्वविद्यामये सर्वतेजोमयसुभास्तरे कोटिकन्दर्पलावण्य शिववामाङ्कवासिनीम् एककालोदिग्नानेकचन्द्रकोट्यर्कपाटलां कालाग्निकोटिसदृशां कान्त्या यावकलोहितां जपाकुसुमसङ्कासामजपा अजपात्मिकां प्रभापाटलितानेककोटिब्रह्माण्डमण्डलाम् कुङ्कुमोदकशङ्काशां दाडिमी कुसुमारुणां बालार्ककोटिभां त्रेक्षां बालेन्दुमुकुटोज्ज्वलां पासाङ्कुशेक्षुकोदण्ड पञ्चबाणलसत्कराम् अचञ्चलतटिकोटिप्रभापिङ्गलवाससा समावृतां सुवृत्तोरु जगनस्तनमण्डलां कोटीरकोटिघटितसुधाकरसुधाप्लुताम् अनर्घरत्नखचितमकुटाञ्जितमस्तकां पारिजातप्रसूनश्री बाहुदम्बिल्लबन्धनां मुक्तालिमाला विलसते अलकाट्यमुकाम्बुजां कलङ्ककार्षनिर्मुक्तशरच्चन्द्रनिभाननां ललाटकान्तिविभवैर्विजितार्कसुधाकरां सान्द्रसौरभ्यसम्पन्न कस्तूरीतिलकाञ्चितां फालभूतिलकीभूतलोचनां कामलोचनां कडाक्षसरणे निर्यत्करुणापूर्णवीक्षणां भ्रूलदाजितकन्दर्पकरकार्मुकविभ्रमाम् विकसत्यलपुष्पश्री विजयोद्यतनाशिकां सूर्येन्दुमण्डलाकारमणिताटङ्कमण्डितां शुक्राकारतिरस्कारी नासाभरणबासुनां रत्नाङ्गुलिलसद्वर्णकर्णपूरोपशोभितां जपाविद्रुमलावण्यललिताधरपल्लवां दाडिमी बीजसन्दोह सन्देहरदनावलीं शीतां सततसङ्कासां कान्तिसन्तानहासिनीं अनौपम्यगुणोपेत क्षिपकोद्देशशोभितां वीणारवगुणादायीन् निजवाणी गुणोदयां कर्पूरवीटिकामोद समाकर्षद्दिगन्धरां मणिदर्पणदर्पज्ञकपोलफलकप्रभां प्रसन्नवदनाम्बोजसमन्दहसितेक्षणां मणिमङ्गलसूत्रेण विलसत्कम्बुगन्धराम् श्रितकल्पलता भुजवल्ली चतुष्टयां तप्तकाञ्जनसन्नद्धवेडोर्याङ्गदभूषणां पद्मरागशिलादर्श गङ्गनाड्यकराम्बुजां रत्नाङ्गुलीयनिखलैर्लसदङ्गुलिपल्लवां तारहारजरीभास्वन्स्तनहाटकभूतराम् पाटीरपङ्ककर्पूरकुङ्कुमालङ्कृतस्तनीं बिन्दुत्रयाद्यवक्त्राब्जस्तनद्विजयगुह्यकां कुचभारणमन्मध्य त्रिवलीललितोदरां मुक्तामाणिक्यवैडूर्यसम्बद्धोदरबन्धनां जाह्नवीसरितावर्तशोभिनाभिविराजिताम् अनर्घरत्नखचितरशनाजगनस्थलां सुवृत्तजङ्गोरुकाण्डां गूढकुल्पां गुलालकां तिञ्जानिमणिमञ्जीरमञ्जुपादाब्जमञ्जुलां रत्नग्रैवेयवलयां मकुटाङ्गदकङ्कणां कम्बुकण्ठीं सुरानसुनासाढ्यां बिम्बोष्ठीमुडुबाननां नवयौवनमध्यस्थां साङ्गाभरणसंयुतां सर्वशृङ्गारवेषाढ्यां सर्वाभरणभूषितां चन्दनागरकर्पूरमृगनाभिसुगन्धिनीं तनुदीर्घाङ्गलीभास्वन्नखचन्द्रविराजितां कारणेशशिरोरत्ननिगृष्टचरणाम्बुजां पञ्चप्रेतासनासीनां पञ्चप्रणवरूपिणीं सृष्टित्युत्पसंहारतिरोधानुग्रहोद्यताम् अष्टत्रिंशत्कलारूपामष्टवाग्देवतावृतां षोडान्यासमहाभूषां षोडशार्णस्वरूपिणीम् इच्छाज्ञानक्रियानन्दचित्पञ्चकविलासिनीं प्रपञ्चादिजगन्मूलं
मूर्तिमन्त्रदैवतमातृकां सप्तकोटिमहामन्त्ररूपिणीं चित्स्वरूपिणीं षडद्वसौगशृङ्गारविहाररसपेशलां षड्विदैक्यानुसन्धानपरचिद्व्योम्नि संस्थितां षडम्बुरुगचक्रान्तस्फुरत्सौधामिनी प्रभाम् षड्वक्त्रगजवक्त्राभ्यां पार्श्वयोरुपसेविताम् अनिमाद्यावृतामाद्यामनिमाद्यष्टसिद्धिदां सकृत्प्रणाममात्रेण विरिञ्चादिपदप्रदां कल्याणगुणसम्पन्नां नतकल्याणदायिनीं सर्वमङ्गलदां देवीं सर्वमङ्गलविग्रहाम् अनेकजन्मसंसिद्ध्य सुकृताराध्यपादुकां सर्वलोकैकजननीं सर्वलोकैकनायिकां सचामराभ्यां श्रीवाग्भ्यां पार्श्वयोरुपवीजितां मन्त्रिणी दण्डिनी नीतिविधानाकर्णनोत्सुकां कलाचीवीटिका छत्रभृङ्गारादरसपादुकां मणिवीणां शुकंशारीं तालवृन्दं कमण्डलुं पानपात्रं स्वर्णवेत्रं पूर्णस्वर्णघटद्वयं जयकाहलिकां भेरीं शङ्खदुन्दुभिमर्दलान् मकरध्वजपङ्क्तिं च हंससिंहध्वजावलीं दिव्यानि धूपपात्राणि तथा सौवर्णदीपिकाम् बिभ्रतीभिश्च बाला अन्नपूर्णा ताराभिरादरात् गायत्र्या चैव सावित्र्या सिद्धलक्ष्म्यादिशक्तिभिः वाग्वादिन्या नकुल्या च तुरगारूढया वृदां कपालशूलधारिण्या शूलिन्या बगलाक्वया सम्पत्कर्या च साम्राज्यलक्ष्म्या च कुरुकुल्लया पद्मावत्या रेणकया भीमकाल्या च दुर्गया नीलकण्ठ्या महाकाल्या भद्रकाल्या च भद्रया गङ्गाद्याद्भिसुरद्भिश्च सरिद्भिश्च मातृभिश्च सुसेवितां महाषोडोदिताशेष देवता गणसेवितां गणेशग्रहनक्षत्रयोगिनीराशिरूपिणीं पञ्चाशत्पीठमध्यस्थां पञ्चाशद्वर्णरूपिणीं मातृकापीठमध्यस्थां मातृकाष्टकवर्गिणीं नवचक्रात्मिकां देवीं नवचक्रादिदेवतां नित्यानन्दमयीं नित्यां नित्या षोडशिकान्वितां सर्वपीठमतीमाद्यां पीठत्रयमध्यगाम् ओड्यानपीठनिलयां गुरुमण्डलनायिकाम् अनन्दयोगिनी बृन्दैः अनिमाद्यैर्महोज्ज्वलैः कोटिकोटिप्रभिन्नैश्च कोटिबालार्कसन्निभैः चतुस्समयविद्या षड्विधैर्योगिनीगणैः षड्दर्शनादिदेवैश्च पञ्चाम्नायादिदेवतैः चतुरायतनोद्भासि गणेशार्कहरीश्वरैः नवावरणदेवीभिः नवधा योगिनीगणैः सेवितामरुणानेककोटिकोट्यर्कपाटलां ब्रह्माणि कोटिसहित ब्रह्मकोटिभिरावृताम् अनेककोटिभिश्चैव बालार्कायुधसन्निभैः नामपारायणपरैर्लक्ष्मीनारायणैस्तुतां ज्वलन्मन्युपरत्युग्रैः रुद्रीयसंस्थितैः रुद्राणि कोटिसहितैरुद्रकोटिभिरार्चिताम् अनेकशरबाघोरबडवाणलभैरवैः दुर्गाभिः कालिकाभिश्च महाकाल्या च संवृतां गणपैर्वीरभद्रैश्च वटिकैः क्षेत्रपालकैः सुकुमारैः कुमारैश्च तथा हरिहरात्मजैः अनेकददिक्पालैश्चन्द्रार्कवसुकोटिभिः सनकाद्यैश्च योगीन्द्रैः सप्तर्षीणां च कोटिभिः नारदादिसुरर्षीणां कोटिभिः परिसेवितां शङ्खपद्मनिधीनां च कोटिभिः परिसेविताम् अप्सरो यक्षगन्धर्वकिन्नराणां च कोटिभिः कोटिभिर्गुह्यकानां च सविद्याधरकोटिभिः भैरवी भैरवानां च कोटिकोटिभिरावृतां सुरासुराणां कोटीनां कोटिभिः परिसेवितां सर्वमन्त्रमयीं देवीं सच्चिदानन्दविग्रहाम् इच्छाज्ञानक्रियारूपमिच्छाकलितविग्रहां परादिवैकरीरूपां महामायां परात्परां महालक्ष्मीं महादेवीं महात्रिपुरसुन्दरीं जगदाक्ला
जगन्नाथनगरीं जगत्सङ्कल्पविग्रहां जगत्सञ्जीवनोद्युक्तां जगद्रञ्जनकारिणीं महाकामकलारूपां चतुरासनसंस्थितां राजराजेश्वराङ्कस्तां राजराजेश्वरेश्वरीम् एवं ध्यात्वा पराशक्तिं हृदि श्रीचक्ररूपिणीं पूर्वोत्तन्यासशुद्धात्मा स्वात्मा भेदेन भावयेत् अन्तर्यागक्रमश्चैव शुद्धिद्रव्यसमन्वितः रक्ताम्बरस्रकालेपरक्तभूषणभूषितः लाक्षारुणगृहे स्थित्वा पूजां कुर्यात् समाहितः आवाहनादिभेदांश्च दशमुद्रा प्रदर्शयेत् यथाशक्ति जपेत् विद्वां श्रीविद्यां सर्वसिद्धिदां सौभाग्यदण्डिनी मुद्रां रिपुजिह्वाग्रहन्त्रिणीं शाक्तं चितलकन् कुर्वन् मुखवेष्टनमाचरेत् पुनः सम्पूर्णया चैव गलोर्ध्वं विन्यसेद्बुधः व्यापकान्ते योनिमुद्रां मुखे क्षिप्त्वाभिवादयेत् ब्रह्मरन्ध्रे न्यसेत् पूर्वं मणिबन्धद्वये पुनः ललाटेनामिकां कृत्वा त्रैलोक्यस्याम्प्यकं प्रभो गुरु उपदिष्टमार्गेण षोडशार्णं न्यसेत्ततः संहारं च तत् सृष्टिं स्थितिन्यासं समाचरेत् ऋष्यादिकन्यासपूर्वं षडङ्गन्यासमाचरेत् चक्रपूजापरो मन्त्री श्रीचक्रार्चनपूर्वकं बिन्दुबिन्दुद्वयारूढहार्दबिन्दुस्वरूपकां महाकामकलारूपामात्मानं भावयेद्धिया सम्पूर्णं चिन्तयेत् विद्वान् ब्रह्मरन्ध्रेरुणप्रभां स्रवत्सृता षोडशार्णं सर्वसौभाग्यदां स्मरेत् षोडशार्णं महामन्त्रं मन्त्रराजोत्तमोत्तमं सकृच्छ्रवणमात्रेण कोटिजन्माघनाशनं महापातककोटीनां भञ्जनं स्मृतिमात्रतः उपपातकदुर्भाग्यशमनं भुक्तिमुक्तिदं विषरोगादिदारिद्र्यमृत्युसंहारकारकं सप्तकोटिमहामन्त्रपारायणफलप्रदं शतरुद्रीयकोटीनां जपयज्ञफलप्रदं चतुस्समुद्रपर्यन्तं भूदानफलदं शिवे सहस्रकोटिगोदानफलदं ध्यानमात्रतः कोट्यश्वमेधफलदं जरामृत्युनिवारणं किं पुनर्बहुनो तेन शिवसायुज्यदायकम् गुटिकापादुका सिद्धिकेचरत्वादिदायकं ब्रह्मविष्णुमहेशाद्यैर्जप्तं यत्पदसिद्धये तत्पदं देशिका लब्धुं षोडशार्णं महामनं सहस्रं प्रजपेत् विद्वान् त्रिशतं शतमेव वा सजीवन्मुक्त एव स्यात् सर्वसौभाग्यसुन्दरः चतुष्षष्टिकलापूर्णहृदयः सदयोदयः श्रीगुरो पादुकामूर्ध्नि श्रीचक्रं हृदि देवता श्रीविद्यायस्य जिह्वाग्रे साक्षात् परमशिवः सहस्रारसुधा षडम्भोरुगमण्डलः आचन्द्रतारकस्थायी निजवंशयशोज्ज्वलः श्रीचक्रदेवी श्रीनाथ स्वात्मानमैक्यमामृसन् त्रैलोक्यमरुणं ध्यात्वा श्रीविद्यां यो जपेत्सुधीः स योगीकृतकृत्यश्च चराचरविभुर्भवेत् सृष्टिस्थितिलयादीनां कृत्याकृत्यविभञ्जकः जङ्गमस्तावरोद्भूत विषविद्रावको विदः दिव्यमङ्गलकल्याणगुणरत्नैरलङ्कृतः मृतसञ्जीवको नित्यो महाद्भुतचरित्रभूः सिद्धचारणगन्धर्व यक्षरक्षोरगैस्तुतः विचरन् सकलान् लोकान् निग्रहानुग्रहक्षमः महालक्ष्मीमयो भूत्वा लक्ष्मीवृन्दैश्च सेवितः भुञ्जानो बहुलान् भोगान् मूर्तिमानिव मन्मतः सृष्टिस्थित्युपसंहार कर्ता शिव इवापरः राजराजेश्वरी रूपो राजराजाभिवन्दितः कुलकोटिं समुद्धृत्य शिवयो ऐक्यमाप्नुयात् इदं ध्यानं मया प्रोक्तं श्रीविद्या प्रीतिदायकं महादेव्यै नमः।